शिव संस्थान की। गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारशिवाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, ओम श्रीकृष्णाय नमः। ओम प्रणवस्य परमेष्ठे परब्रह्मर्षि परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम। पूर्वोक्ते गुणविशेषणविशिष्टायां शुभपुण्यतिथौ श्रीमन्मध्वाचार्याणां हृदय कमलमध्ये निवासी अनन्तकल्याणगुणपरिपूर्णक्षीराब्धिशायी श्रीविष्णु प्रेरणया श्रीविष्णुप्रीत्यर्थं वर्तमाने व्यवहारिके हेमलम्बि नाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे पौर्णम्यामध्यवासरः सौम्यवासरयुक्तायां श्रीविष्णु प्रेरणया श्रीविष्णुप्रीत्यर्थम् अस्माकं सर्वेषां सह कुटुम्बानां क्षेम स्वस्ति स्थैर्य वीर्य विजय अभयारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकामोक्ष चातुर्विध पुण्यपुरुषा सिद्ध्यर्थं ओम काशी मठाधिपति श्रीमत् राघवेंद्र तीर्थानां ओम तदंग श्री तदंग पाद गुरु पूजा गुरु पूजा करिष्ये। मध्वगुरुभ्यो नमः। मध्वगुरुभ्यो नमः। इदं ते पाद्यम् अस्तपाद्यं स्वपाद्यमस्तु इदं ते अर्घ्यम् अस्त्वर्घ्यम् इमे वक्षताः सुन्तक्षताः इमानि पुष्पाणि सुपुष्पाणि अत्र गन्धपत्र वायुर्धूप स्वस्ति सकलाराधनैः स्वर्चितमस्तु। अनेन मध्वगुरुपूजाराधनेन भगवान् मध्वान्तर्गत वेदव्यासनारायणमूर्तिप्रियतां प्रीतो भवतु तत्स श्रीहरिकृष्णार्पणमस्तु। ॐ चरणं पवित्रमिततं पुराणमेन पुत्रसुतानि तेन पवित्रेण शुद्धेन पूतादिपापा नमरादितरेमा। अस्मिन् राष्ट्रे श्रमावेशयामि तो देवी प्रतपश्याम्यापः दक्षिणं पादमने राष्ट्रे पूर्व चरणं पवित्रमिततं पुराणमेन पवित्रेण पवित्रेण शुद्धेन पूताति पापा नमरादितरेमा। इदं ते पादमस्मा इदं ते तमासनमस्तु सुखासनम् इदं ते अर्घ्यमस्वर्घ्यम् गन्धद्वारान्दुरादर्शामितपुष्टां गिरीशिणीम् ईश्वरीं सर्वभूतानां तामिहोपवेत्रीं या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्थानो मुञ्चन्तः। फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्थानो हिरण्यगर्भगर्भस्थं हेमबीजविभावसोः अनन्तपुण्यप्रदम् अतः शान्तिं प्रयच्छ मे। ओम ध्रुवाद्योर्ध्रुवा पृथ्वी ध्रुवा सपर्वताय मे ध्रुवं विश्वामिजं जगत् ध्रुवो राजाभिषामयं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं ध्रुवं। नानागोत्रेभ्यः ब्राह्मणेभ्यः यथा दक्षिणा प्रदानं करिष्ये। दक्षिणावदामि दिमानि चित्रा दक्षिणावदामि सूर्या सह दक्षिणावन्तमृतं भजन्ते दक्षिणावन्तप्रतिरन्तायुः। अपावर्तयतीनां ब्रह्मा भवति सारथिः श्रीवर्चस्वमायुष्यमारोग्यमाविधाच्योपमामह्यते धनं धान्यं पशुं संवत्सरं दीर्घमायुः। ॐ सर्वस्यार्थे सर्वसिद्धे सर्वमेव तेनाप्नोति स्वस्ति मन्त्रासा सत्या सर्वा सन्तो श्रीहरिगुरुप्रसादसिद्धिरस्तु। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च। ಗಣ.